हरिश्चंद्र ब्रह्मन् श्री विष्णु कवचम् कीदृशं किं प्रपालकम् प्रणोक्तं कर्षिच्छन्द देवतं किं दृशं मुने अगस्त्य हरिश्चंद्र प्रवक्ष्यामि शृणुष्वावहितो धुना श्री विष्णु कवचम् दिव्यं रहस्यं सर्वगोपितम् सृष्ट्यादो कमलास्थाय ब्रह्मणे हरिणोदितम् कारुण्येन मम प्रोक्तम् ब्रह्मणो क्षीरसागरे गोपनीयं प्रयत्नेन भवता तु जयप्रदम् ओमस्य श्री विष्णुकवचस्तोत्र महामंत्रस्य ब्रह्मार्षिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्धिरथे जपे विनियोगः ओम केशवाय अंगुष्ठाभ्यां नमः ओम नारायणाय तर्जनीभ्यां नमः ओम माधवाय मध्यमाभ्यां नमः ओम गोविंदाय नामिकाभ्यां नमः ओम विष्णवे कनिष्ठिकाभ्यां नमः ओम मधुसूदनाय करदलकरपृष्ठाभ्यां नमः ओम त्रिविक्रमाय हृदयाय नमः ओम वामनाय शिरसे स्वाहा ओम श्रीधराय शिखाये भूषण ओम ऋषिकेशाय कवचाय हुम ओम पद्मनाभाय नेत्रत्रयाय भूषण ओम दामोदराय अस्त्राय फट भूर्भुवस्वरोतोमिति दिग्बन्धः अथ ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकांतं कमलनयनं योगिभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामपीतकौशेयवासं श्रीवत्सांगं कौस्तुभोभासितांगं पुन्नोपेतं पुंडरीकायताक्षं विष्णुं वंदे सर्वलोकैकनाथं सशंखचक्रं सकिरीटीकुंडलं सपीतवस्त्रं सरसीरुरोक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसाचतुर्भुजं ओं पूर्वतो मां हरिपातु पश्चाश्री सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्ताशारं भृत्सदा पादो पातु सरोजांगी अंगे पातु जनार्दनः जानुने मे जगन्नाथ गुरु पातु त्रिविक्रमः गुह्यं पातु ऋषिकेश पृष्ठं पातु ममाव्ययः पातु नाभिं ममादन्त कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष पातु नृकेसरी करो मे कालियाराति भुजो भक्तार्तिभञ्जनः कंठं कालामुदश्याम स्कंधो मे कंसमर्दनः नारायणो मे व्यानासां कर्णो मे च प्रभञ्जनः कपालं पातु वैकुंठ जिह्वां पातु दयानिधिः आस्यां दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवो मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्द शिखां गरुडवाहनः मां शेषशायि सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो मां अपद्भ्यो वतु माधवः पूर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमंगलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनं एवं जाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं यः पठेच्छुद्य सर्वत्र विजयी भवेत् इति श्रीविष्णुकवचस्तोत्रं सम्पूर्णम्।